वने कमलासनमावाहयामि दीपे श्रियमावाहयामि धूपे भवनावाहयामि आवाहितेभ्यः अखण्डदीपाधिष्ठानश्री नमः आसनं परिकल्पयामि प्राच्याम् इन्द्रम् खर्जूर पंडू రెండు ఒక్కలు ₹1 బిళ్ళ చూపించండి ओम मध्यमते ब्रह्मयज्ञानमसंवरस्ताद्विषीमक सुरजो वेनावः सबुद्ध्यापभमास्य विष्ठा सतश्त्रयोनमशतश्रवः ओम भू ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः आसनं परिकल्पयामि ओम प्राच्याम् इन्द्रम् प्रवयन्तम् वृत्रकष्टमन्तकं सवितारविन्दं दधातु शकरस्रोतस्य लोकमिन्द्रं मन्ये पितरं मातरं च इन्द्रमावाहयामि सजीवतिमावाहयामि